Chapter 11, Sloka 40. Namah purastadata prishtataste. Namah purastadata prishtataste. Namah purastadata prishtataste. Namostu te sarvata eva sarva. Namostu te sarvata eva sarva. Namostu te sarvata eva sarva. Namah purastadata prishtataste. नमोऽस्तु ते सर्वत एव सर्व। नमः पुरस्तादत पृष्ठतस्ते। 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 नमोऽस्तु ते सर्वत एव सर्व। अनन्तवीर्यामितविक्रमस्त्वम्। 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 सर्वं समाप्नोषि ततोषि सर्वः। सर्वं समाप्नोषि ततोषि सर्वः। सर्वं समाप्नोषि ततोषि सर्वः। अनन्तवीर्यामितविक्रमस्त्वम्। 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 सर्वं समाप्नोषि ततोषि सर्वः। नमः पुरस्तादत पृष्ठतस्ते। नमोऽस्तु ते सर्वत एव सर्व। अनन्तवीर्यामितविक्रमस्त्वम्। सर्वं समाप्नोषि ततोषि सर्वः। Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, Sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.